नमस्ते प्रिय प्रेक्षकाः। अत्र श्री वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः ध्यानयोगमिति षष्ठतम अध्यायात् समुद्धृतः 17तम श्लोकः अहमत्र पठामि। युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः। अथ श्लोकस्य पदच्छेदः। युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगः भवति दुःखः। अथ अन्वयः। युक्ताहारविहारस्य कर्मसु युक्तचेष्टस्य युक्तस्वप्नावबोधस्य योगः दुःखः भवति। अनन्तरम् आशयस्य मितत्व आहारविहारयुक्तस्य कर्तव्यकर्मसु नियतरूपेण वर्तमानस्य निद्राजाग्रतावस्थायां निष्ठां पालयतः साधकस्य ध्यानयोगं दुःखनाशकरं भवतीति अर्जुनः कृष्णं प्रति उपदिशति। धन्यवादः।